नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। श्री भगवानुवाच, दूरेण ह्यवरं कर्म बुद्धियोगा धनंजया, बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः। बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते, तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः, जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति, तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला, समाधावचला बुद्धिः तदा योगमवाप्स्यसि। अर्जुन उवाच, स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव। स्थितधी किं प्रभाषेत किमासीत व्रजेत किम्। श्रीभगवानुवाच, प्रजहाति यदा कामान् सर्वान् पार्थमनुगतान्, आत्मनेवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहा, वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेह तत्तत्प्राप्य शुभाशुभम्, नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः, इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः, रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः, इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। ॐ नमो नारायणाय, ॐ नमो नारायणाय, ॐ नमो नारायणाय। लोकाः समस्ताः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्ति।